జగిత్యాల పట్టణంలోని శ్రీనిధి పాఠశాలలో బుధవారం వసంత పంచమిని పురస్కరించుకుని వసంత పంచమి వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా సరస్వతి మాత చిత్రపటానికి పూలమాలలు వేసి జ్యోతి ప్రజ్వలన చేసి వైదిక కార్యక్రమాలు నిర్వహించారు. ఈ సందర్భంగా విద్యార్థులచే సరస్వతి పూజలు నిర్వహించారు. ఈ కార్యక్రమంలో పాఠశాల కరెస్పాండెంట్, ప్రిన్సిపల్, ఉపాధ్యాయ బృందము, విద్యార్థులు తదితరులు పాల్గొన్నారు. आपो जलेदानः सुतोदस्नानोपया सकल पूजा परिपूर्ण ओम जातवेदसे सर्वामसो मदादिदवन्दः दिवेदः तलः परुषदं दुर्ध्यान विश्वानावे वसन्तं दुर्गादिग्नः कामज्ञो नागप्रसादवन्ते वैरोजने करोपरियसुष्टा दुर्गां देवीं शरणं प्रपद्ये तलः परुषदं दुर्ध्यान कामदेव दुर्गादिग्नः ततो समेत्यो परिजनातो दार्भ्य सर्वहितन्दे विष्णावनसंचरेण नागसवर्तो विदम्बदानो विष्णवेल्लोकः इहमादेव प्रचोदयात् अभिषेकस्नानो प्रयामि स्नानानन्तरं सर्वाय देवताः श्रीनाथे वस्त्रोपवस्त्रार्थे कार्पासवस्त्रनोर्पयामि अक्षितल्वेण्डे यज्ञोपवीतार्थे सर्वाभरणार्थे सुरामनोर्पयामि गन्धक्रियं परिमलगन्धान्तर्यं गन्धस्योपरि अक्षितल्वेण्डः गन्धस्योपरि अलङ्करणार्थे अक्षितानोर्पयामि अश्वकुम्भवेण्डे हरिद्राचूर्णनोर्पयामि हरिद्रारचितेमि पुष्पैश्च पूजयामि ओम सिद्धे नमः ओम मेधाय नमः ओम सावित्र्यै नमः ओम विजयाय नमः ओम जयाय नमः ओम देवसेनाय नमः ओम स्वराय नमः ओम धूपवदता देवतमुखा आग्रे सर्वदेवानां धूपोऽयं प्रदीप्यते धूपमाघ्रापयामि देवाय परमात्मने कायमानदासुराधिपेर ज्योतिर्नमोऽस्ते साक्षात् दीपं समर्पयामि धूपदीपानुपात्रे आवाय गौरी देवताभ्यो नमः नमस्कार चक्रमुपारकाश्मीरः ब्रह्मवर्णये त्रिवेद्य ओम प्राणात्मने नमः अवानात्मने नमः ज्ञानात्मने भक्तं समर्पयामि उपवासनार्थे सुवर्णपुष्पदक्षिणां समर्पयामि मण्डलनीराजनदीपं हिरण्यपात्रं मदो पूर्णं ददाति मदव्योधाने एतना ब्रह्मणो महर्वे एकदैव यजमाना इष्टयो ददाति प्रहारं प्रणामसन्नमुल्यां भवं भवानि श्रीजन्मनां विजयत्वानन्दमहानिलाय सुदर्शया जनेन वरक्षणो तन्त्रपुष्पम् अल्लाह आत्मप्रदर्शने नमस्कारां समर्पयामि हरे देवी नारायणि नमोस्तुते सर्वभागा प्रशमनं त्रैलोक्यस्य गृह्णन्तु उत्तरे शुभकर्मण्यविज्ञमस्तु गौरी प्रसादं यजमानस्य शिरसा गृह्णातु दीर्घसमनोलेन भवतु सम्मानयुक्तोजे यापनीयापरापुष्पायाश्च पुष्पिणीः देवतामावाहयामि आवाहयामि पूजयामि महासरस्वती देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थे पुष्पं समर्पयामि आधारविन्दयोः आज्ञं समर्पयामि हस्तयोः आज्ञं समर्पयामि दुर्गासमये भयस्तमये रजस्तमये हृदयस्तमये मतिजमये नारायणो वामेकस्यास्तु जयते नारायणात्मनो जयते मनस्सर्वे ध्यात धम्मराजोदापदे विश्वसनारणे नारायणात्मा जयते यावत् नारायण आगे